नमः सोमाय च रुद्राय च नमः शाम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीताय च कूल्याय च नमः पार्याय च वाजाय च नमः प्रतरणाय चोतरणाय च नमः आतार्याय च लाजाय च नमः षष्प्याय च पेन्याय च नमः शिखत्याय च प्रवाहाय च।